कालाभ्रोत्पल कालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम्। दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम्। रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बि मालाञ्चितम्। दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्ध्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लूतावृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना। पाषाण्येक्षुरिकास्त्र पाशदलितग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम्। प्राजानृत्तस्वरूपकं चटचटज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक्। हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थित भीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो। भूतप्रेत पिशाच राक्षसकला निर्घातपाता इव। उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्रीअघोराष्टकं सम्पूर्णम्। कालाभ्रोत्पल कालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम्। दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम्। रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बि मालाञ्चितम्। दक्षान्त्रं। डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लौता वृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना। पाषाण्येक्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम्। प्राजानृत्तस्वरूपकं चटचटज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक्। हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थित भीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो। भूतप्रेतपिशाच राक्षसकला निर्घातपाता इव। उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्री अघोराष्टकं सम्पूर्णम्। कालाभ्रोत्पल कालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम्। दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम्। रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बिमालाञ्चितम्। दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लौता वृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना पाषाण्येक्षुरिकास्त्र पाशदलित ग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम् प्राजानृत्तस्वरूपकं चटचटज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्ध हस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थित भीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेत पिशाच राक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्री अघोराष्टकं सम्पूर्णम्। कालाभ्रोत्पल कालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बिमालाञ्चितम् दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लौतावृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना पाषाण्येक्षुरिकास्त्र पाशदलित ग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम्। राजानृत्तस्वरूपकं चट चट ज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थित भीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेत पिशाच राक्षस कला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्री अघोराष्टकं सम्पूर्णम्। कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम्। दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम्। रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बिमालाञ्चितम्। दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लूतावृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्र नाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना। पाषाण्येक्षुरिकास्त्र पाशदलित ग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम्। प्राजानृत्तस्वरूपकं चट चट ज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थित भीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाच राक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्रीअघोराष्टकं सम्पूर्णम्। कालाभ्रोत्पल कालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्य स्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बिमालाञ्चितम् दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम् श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लौतावृश्चिकराजराजित महाहाराङ्कितोरस्थलम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्र नाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना पाषाण्येक्षुरिकास्त्र पाशदलित ग्रन्थिं शिवास्त्राह्वयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम् प्राजानृत्तस्वरूपकं चटचटज्वालाग्नितेजःकचम् जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम् स्वावृत्त्या स्थितभीषणाङ्कनिकर प्रारब्ध सौभाग्यकम् वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाच राक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। इति श्रीअघोराष्टकं सम्पूर्णम्। करुणाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम्। दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम्। रक्ताकोरकरक्तमाल्यरचितं रुचिरं रक्तानुलेपप्रियम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बित किङ्किणी मणिगण प्रालम्बिमालाञ्चितम्। दक्षान्त्रं डमरुं पिशाचमनिशं शूलं च मूलं करे। घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्निजर्धजस्थितश्रुतिगल श्रीहस्तपादाम्बुजम्। श्रीमद्दोकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम्। लूतावृश्चिकराजराजित महाहाराङ्कितोरस्थलम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डल यत्कृन्तति प्राणिना। पाषाण्येक्षुरिकास्त्र पाशदलित ग्रन्थिं शिवास्त्राह्वयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छूलकम्। प्राजानृत्तस्वरूपकं चटचटज्वालाग्नितेजः कचम्। जानुभ्यां प्रचटत्कृतास्त्रगृण्डमालान्वितम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्ट सर्पदुरित प्रध्वंसनोद्योगयुक्। हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रा परम्। स्वावृत्त्या स्थितभीषणाङ्कनिकर प्रारब्ध सौभाग्यकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाञ्छितापघनवन्मर्त्याश्च वज्रार्चिषो। भूतप्रेत पिशाच राक्षसकला निर्घातपाता इव। उत्सन्नाश्च भवन्ति सर्वदुरित प्रोच्चाटनोत्पादकम्। वन्देऽभीष्टफलाप्तये अङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्।